యా సంభ్రమ सिद्धिर्भवतु मे सदा गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः कंठमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्मामाराध्यां हरिहरविरिञ्चाद्विभिरपि प्रणन्तुं स्तोतुं वा कृतपुण्यप्रभवति या कुन्देन्दुकुशारहारद्रव या शुभ्रवस्त्रां वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः बुद्धिप्रदां शारदां बुद्धिप्रदां शारदां बुद्धिप्रदां शारदां. Thank you for filling the atmosphere with serenity and devotion. Next we have lighting of the lamp. Light symbolizes knowledge, hope and new beginnings. The lighting of the lamp marks the triumph of wisdom over ignorance. We request our respected dignitaries to kindly proceed for the lighting of the lamp. With this, we officially inaugurate Abhyas Sambrama 2025-2026.